यथा अदृमग्स्त्रियै पुमान् यथा स्त्री तृप्यति भृगोऽसि प्रिये प्रिया एवं भगस्य तृप्याणि यज्ञस्य काम्यः प्रियः ददामीत्यग्निर्वदति रथेति वायुराः तत् हन्तेति सत्यं चन्द्रमाः आदित्यः सत्यमोमिति आपस्तत् सत्यमाभरन् यशो यज्ञस्य दक्षिणा समृद्ध्यता यज्ञो मे कामः समृद्ध्यता प्रजा मे कामः समृद्ध्यता पशवो मे कामः समृद्ध्यता कृष्णयोरततार्थपम् कामस्य तृप्तिमानन्दम् तस्याग्ने भाटगे हमा मोदः प्रमोद आनन्दः मुष्कयोर्निहितः सपः सुदेव कामस्य द्रव्याणि दक्षिणानां प्रतिग्रहे मनसश्चित्तमाकूतिम् वाचः सत्यमशीमहि पशूनामो रूपमन्यस्य यशस्वीश्रयतां मयि यथाहमस्या अदृपग्स्त्रियै पुमान् यथा स्त्री तृप्यति भुगोऽसि प्रिये प्रिया एवं भगस्य तृप्याणि यज्ञस्य काम्यः प्रियः ददामीत्यग्निर्वदति तथेति वायुराह तत् हन्तेति सत्यं चन्द्रमाः आदित्यः सत्यमोमिति आपस्तत् सत्यमाभरन् यशो यज्ञस्य दक्षिणा క్షతమౌట అనంటే తగ్గుట, అక్షతములు అనంటే ఎప్పటికీ కూడా తగ్గనటువంటి చెరగనటువంటి శాశ్వతమైనటువంటి బ్రహ్మతేజస్సును సమర్పిస్తూ ఉంటాయి. చక్కగా ముత్యాల